ब्रह्मण्याधाय कर्माणि। ब्रह्मण्याधाय कर्माणि। ब्रह्मण्याधाय कर्माणि। सङ्गं त्यक्त्वा करोति यः। सङ्गं त्यक्त्वा करोति यः। सङ्गं त्यक्त्वा करोति यः। लिप्यते न स पापेन। लिप्यते न स पापेन। लिप्यते न स पापेन। पद्मपत्रमिवाम्भसा। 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 ब्रह्मण्याधाय कर्माणि सङ्गं त्यक्त्वा करोति यः। लिप्यते न स पापेन। पद्मपत्रमिवाम्भसा। ब्रह्मण्याधाय कर्माणि सङ्गं त्यक्त्वा करोति यः। लिप्यते न स पापेन। पद्मपत्रमिवाम्भसा। कायेन मनसा बुद्ध्या। कायेन मनसा बुद्ध्या। कायेन मनसा बुद्ध्या। केवलैरिन्द्रियैरपि। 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 योगिनः कर्म कुर्वन्ति। योगिनः कर्म कुर्वन्ति। योगिनः कर्म कुर्वन्ति। सङ्गं त्यक्त्वात्मशुद्धये। सङ्गं त्यक्त्वात्मशुद्धये। सङ्गं त्यक्त्वात्मशुद्धये। कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति। सङ्गं त्यक्त्वात्मशुद्धये। कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति। सङ्गं त्यक्त्वात्मशुद्धये। ॐ तत्सत्। श्रीकृष्णार्पणमस्तु।